पदक्रमविशेषज्ञो वर्णक्रमविचक्षणः स्वरमात्राविशेषज्ञो गच्छेदाचार्यसम्पदम् जटामालाशिखारेखा गजो दण्डो रथो गणः अष्टौ विकृतयः प्रोक्ता क्रमपूर्वा महर्षिभिः। अथ शुक्लयजुर्वेदीयः महामृत्युञ्जय इति मन्त्रः। अस्य मन्त्रस्य वसिष्ठऋषिः अनुष्टुप् छन्दः श्रीमहामृत्युञ्जय रुद्रदेवता ब्रह्मयज्ञजपे विनियोगः। अथ संहितापाठः। हरिः ॐ त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनं उर्वारुकमिव बन्धनान् मृत्योर्मुक्षीयमामृतात् त्र्यम्बकं यजामहे सुगन्धिं पतिवेदनम् उर्वारुकमिव बन्धनात् मुक्षीयमामृतः। अथ पदपाठः। त्र्यम्बकमिति त्र्यम्बकं यजामहे सुगन्धिमिति सुगन्धिं पुष्टिवर्धनमिति पुष्टिवर्धनम् उर्वारुकमिवेत्युर्वारुकम् इव बन्धनात् मृत्योः मुक्षीयमा अमृतादित्यमृतात् पतिवेदनमिति पतिवेदनम् इतः मुक्षीय मा अमुत इति अमुतः। अथ क्रमपाठः। त्र्यम्बकं यजामहे त्र्यम्बकमिति त्र्यम्बकं यजामहे सुगन्धिं सुगन्धिं पुष्टिवर्धनम् सुगन्धिमिति सुगन्धिं पुष्टिवर्धनमिति पुष्टिवर्धनम् उर्वारुकमिव बन्धनात् उर्वारुकमिवेत्युर्वारुकम् इव बन्धनान् मृत्योर्मुक्षीयमामृतात् अमृतादित्यमृतात् पतिवेदनमितः पतिवेदनमिति पतिवेदनम् इतो मुक्षीयमामुतः अमुत इति अमुतः। अथ जटापाठः। त्र्यम्बकं यजामहे त्र्यम्बकं यजामहे त्र्यम्बकमिति त्र्यम्बकं यजामहे सुगन्धिं यजामहे सुगन्धिं पुष्टिवर्धनं सुगन्धिं पुष्टिवर्धनं सुगन्धिमिति सुगन्धिं पुष्टिवर्धनमिति पुष्टिवर्धनम् उर्वारुकमिव बन्धनादुर्वारुकमिवोर्वारुकमिव बन्धनात् उर्वारुकमिवेत्युर्वारुकम् इव बन्धनात्
मृत्योर्बन्धनान् बन्धनान् मृत्योः मृत्योर्मुक्षीय मुक्षीय मृत्योर्मुक्षीय मुक्षीय मा मुक्षीय मुक्षीय मामृतादमृतान् मामृतात् अमृतादित्यमृतात् पतिवेदनमित इतः पतिवेदनं पतिवेदनमितः पतिवेदनमिति पतिवेदनम् इतो मुक्षीय मुक्षीयेत इतो मुक्षीय मुक्षीय मा मुक्षीय मुक्षीय मामुतो मुतो मामुतः अमुत इति अमुतः अथ घनपाठः त्र्यम्बकं यजामहे यजामहे त्र्यम्बकं त्र्यम्बकं यजामहे सुगन्धिको सुगन्धिं यजामहे त्र्यम्बकं त्र्यम्बकं यजामहे सुगन्धिं त्र्यम्बकमिति त्र्यम्बकम् यजामहे सुगन्धिं सुगन्धिं यजामहे यजामहे सुगन्धिं पुष्टिवर्धनं पुष्टिवर्धनगो सुगन्धिं यजामहे यजामहे सुगन्धिं पुष्टिवर्धनं सुगन्धिमिति सुगन्धिं पुष्टिवर्धनमिति पुष्टिवर्धनम् उर्वारुकमिव बन्धनात् बन्धनात् उर्वारुकमिवोर्वारुकमिव बन्धनान् मृत्योर्बन्धनान् उर्वारुकमिवोर्वारुकमिव बन्धनान् मृत्योः उर्वारुकमिवेत्युर्वारुकम् इव बन्धनान् मृत्योर्बन्धनात् बन्धनान् मृत्योर्मुक्षीय मुक्षीय मृत्योर्बन्धनात् बन्धनान् मृत्योर्मुक्षीय मृत्योर्मुक्षीय मुक्षीय मृत्योर्मुक्षीय मा मुक्षीय मृत्योर्मुक्षीय मुक्षीय मा मुक्षीय मुक्षीय मामृतादमृतान् मुक्षीय मुक्षीय मामृतात् मामृतादमृतान् मामृतात् अमृतादित्यमृतात् पतिवेदनमित इतः पतिवेदनं पतिवेदनमितो मुक्षीय मुक्षीयेतः पतिवेदनं पतिवेदनमितो मुक्षीय पतिवेदनमिति पतिवेदनम् इतो मुक्षीय मुक्षीयेत इतो मुक्षीय मुक्षीयेत इतो मुक्षीय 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 मुतो मुतो मुक्षीय मुक्षीय मुतः मामुतो मुतो मामुतः अमुत इति अमुतः हरिः ओम्।